ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ 39तमं दशकं देवानाम् अमृतोपलब्धाभिप्रकारवर्णनम् उद्युद्धरणवर्णनम्। उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणा ननु नीयदेवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यस्वयूथ्यकलः दितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेवदैत्या लीलाविलासगतिभिः समदास् सुधां तमाम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधं व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथ मालिमुखान् जगन्थ शक्रो जघानबलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधे नमुचौचलूने फेनेन नारदगिरान् यरुणो रणं त्वं योषा वपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा ब्रवीदमिभद्मतं त्वमथो तिरोधाः आरामसीमनि च कन्दुकघातलीला लोलायमाननयनां कमनीमनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनोभू वेगादनुदनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विधृतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।